श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ द्वाविंशतितमं दशकम्। अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथामृहाक्रमे। पुरोर्गिरा काननमेत्य दृष्टवान् रुधुष्टशीलां कुलटां मदाकुलां। स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन्। अधर्मकारी दशमे भवन् पुनः दधौ भवन्नामयुते सुते रतिम्। समृत्युकाले यमराजकिङ्करान् भयङ्करां त्रीनभिलक्षयन् धिया पुरा मनाः त्वत्कृतिवासना बला जुहावनारायण नामकं कृतम्। दुराशयस्यापि तदा त्वनीकत्वत्वदीयनामाक्षरमात्रवैभवात् पुरोऽभिपेतुर्भवदीयपार्षदाः चतुर्भुजा पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चते चारुरुधुर्बलादमी। निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन्। भवन्तु पापानि कथन्तु निःकृते कृतेऽपि भो दण्डनमस्ति पण्डिताः। ननु स्तुतिर्विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे। श्रुतिस्मृतिभ्यो विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम्। अनन्तसेवा तु निकृन्तद्वयी इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता। यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे। नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्यघौघान् महिमास्य तादृशः। यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इति ऋतैर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते। भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ। स्वकिङ्करा वेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति। स्वकीयभृत्या न शिशिक्षदुच्चकैः तदेव वातालयनाथ पाहि माम्। इति श्रीमन्नारायणीये अजामिलोपाख्यनामा द्वाविंशतितमं दशकम् समाप्तम्। अथ त्रयोविंशतितमं दशकम् दक्षचरितम् चित्तकेतूपाख्यानं च। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनो व्यथितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरन्धति तताञ्च वधूमसिग्नीम्। तस्यात्मजास्त्वयुतमीश पुनः सहस्रम्
श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापम् भक्तोत्तमत्रिशिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः पुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वस्तोत्रवर्णितमजापयदिन्द्रमाझो देवत्वदीयमहिमा खलु सर्वचैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रहीनृपतिरङ्गिरसः प्रभावात् लब्धैकपुत्रमथ तत्र हते सपत्नी सङ्ख्यैरमुख्य दवष्टव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य तस्य जीवम् कस्यास्मुपुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्शनविधो नृपतिज्ञयुङ्क्ता स्तोत्रम् च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितं स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण भद्रनुसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधाता त्वद्भक्तमौलिरथसोऽपि च लक्ष्यलक्ष्यम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचारा अत्यन्तसङ्गविलयाय भवत्प्रनुन्नः नूनं सरूप्य गिरिमाप्य सह महः निःशङ्कमङ्ककृतवल्लभमङ्गचारिम् तं शङ्करं परिहतन्नु मयाभिषेपे निःसम्भ्रमः त्वयमयाचितशापमोक्षः रुद्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः वदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेषाम् इति श्रीमन्नारायणीये दक्षचरितम् चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते षष्ठस्कन्धं समाप्तम्।